भक्ति नकाशित साधना शक्ति परम श्रद्धा सुमंजरि तदीयं स्वागतं कुरु महामहनीयमेधाविन् तदीयं स्वागतं कुरु किमाधिकं ब्रूमे श्रीमन् निवेदन् मे ते देदेकं न बाला विस्मृतिं नेया त्वदीयं स्वागतं कुरु न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं न पुष्पं चन्दनं श्रीमन् तदीयं स्वागतं कुरु महामहनीयमेधाविन् तदीयं स्वागतं कुरु धन्यवाद महोदय। धन्यवाद भगिनी। प्रणति भावै व्यवहरामः स्वागतं शुभवन्दनं समागतानाम् अतिथीनां स्वागतं कर्तुम् अहम् अस्माकं समन्वयकं श्रीमन्तं धीरज मेठाणी महाभागं सादरं निवेदयामि। हरि ओम। ध्वनिं श्रूयते? आं श्रूयते भगिनि, श्रूयते। ध्वनि अस्ति महोदय। आं कदाचित् नास्ति वा? महोदयः अस्ति। क्षम्यताम्। पुनः अहम् समागतानाम् अतिथीनां स्वागतं कर्तुम् अस्माकं वीणा भगिनी आह्वयामि। वीणा भगिनी। एकनिमेषं भगिनि, एकनिमेषं। एकम् अनुभवं तत्पर्यन्तं वयं श्रोतुं शक्नुमः। भगिनी सम्यक् महोदय। एकवारं काल् करोमि महोदय, अतः एकनिमेषम्। भवती करोति? अहं करोमि। अहमेव करोमि, एकनिमेषम्। भगिनी तावत् एकम् अनुभवं कारयतु। अस्तु, हरि ओम्।
अस्तु इदानीं परिचयं हरि ओम्। कारयामि। अद्य अस्य मासस्य प्रेरणा सत्रेऽस्मिन् अस्माकं वाक्यं वर्तते यत् संस्कृतस्य परम विद्वांसः अस्मन्मध्ये समागताः सन्ति। श्रीमन्तः डॉक्टर रविनाथ शुक्ल महोदयः व्याकरण विभागस्य अध्यक्षः सन्ति। पुनः श्री सांगवेद वेद पाठशाला अस्ति, सांगवेद संस्कृत महाविद्यालयः अस्ति। महोदया तत्र अध्यक्षरूपेण पदम् अलङ्कुर्वन्ति विभागस्य। तामेश्वरनाथ संत कबीर नगरम् इति उत्तरप्रदेशे। पुनः अहं महोदयस्य पौनः पुण्येन स्वागतम् एवं अभिनन्दनं करोमि। अस्तु, धन्यवादः। वेदिका जी अग्रे करोतु, अग्रे वर्धयतु। डोंट डिस्टर्ब मी। अस्तु, सुभाषित कथन क्रमे अहं वत्सला महोदयां निवेदयामि। वत्सला महोदया, सुभाषितं। नमस्कार सर्वेभ्यः। मम नाम वत्सला कुमारी, अहं बेंगलुरु नगरे निवसामि। अहम् इदानीं सुभाषितं वदामि। पद्माकरं दिनकरो विकचीकरोति, चन्द्रो विकासयति कैरवचक्रवालम्, नाभ्यर्थितो जलधरोऽपि जलं ददाति, सन्तः स्वयं परहिते निहिताभियोगाः। तात्पर्यम्: सूर्यं कमलानि विकचीकरोति, चन्द्रः कुमुदानि विकासयति, मेघाः अपि प्रार्थनां विना जलं यच्छति। एवमेव महापुरुषाः सदा अन्येषां हितं कर्तुं स्वयमेव प्रवर्तन्ते। यथा प्रकृतिः सर्वेषां हितकरा भवति, तथैव महापुरुषाः अपि सदा स्वाभाविकतया परहितं प्रवृत्ता भवन्ति। नमस्कारः। अत्युत्तमम्। अधुना कक्षागतम् अनुभवं वक्तुम् उषा गुप्ता महोदयाम् आह्वयामि। आम्, सर्वेभ्यः नमो नमः। मम नाम उषा गुप्ता, अहं लखनौ नगरात् अस्मि। इदानीम् अहं गोवा नगरात् वदामि। सर्वप्रथमम् अहं सर्वेभ्यः माननीयेभ्यः प्रति आभारं व्यक्तं करोमि। मह्यं वक्तुं अवसरः दत्तवन्तः। उत्तर प्रदेश संस्कृत संस्थानेन संचालितं निःशुल्क संस्कृत शिक्षणस्य अति श्लाघनीयः अस्ति। अहं संस्थानं तथा उत्तर प्रदेश शासनं प्रति देववाणी संस्कृतस्य प्रचार प्रसारार्थे आभारं व्यक्तं करोमि। अहं पूर्वं पूजा महोदयायाः कक्षायां पठितवती। इदानीम् अमित महोदयस्य कक्षायां पठामि। अस्याः कक्षायाः माध्यमेन अहं सुबन्त तिङन्त प्रत्ययम्, आत्मनेपदी परस्मैपदी धातुरूपाणि प्रत्ययम्, पाणिपदी परस्मैपदी धातुरूपाणि, विशेष्य विशेषण प्रयोगः, उपपद विभक्तीनां बिन्दूनां पठितवती। संस्थानस्य सर्वे शिक्षक शिक्षिकाः संस्कृत भाषायाः प्रचारार्थे समर्पिताः सन्ति। ते सर्वेभ्यः स्नेहेन रोचक विधया पाठयन्ति।
इदानीं बहवः जनाः संस्कृतस्य विभिन्नकक्षासु अध्ययनं कुर्वन्ति। एतेषां सहाय्येन वयं संस्कृतभाषणं कर्तुं सक्षमाः। सर्वभाषाणां जननी देववाणी संस्कृतस्य प्रसारेण एव अस्माकं भारतीयसंस्कृतिः अपि सुरक्षितं समृद्धं च भविष्यति। क्षणस्य प्रयासः स्वागतयोग्यः अस्ति। संस्थानेन आत्मानं योजयित्वा अहं गौरवम् अनुभवामि। धन्यवादः। उत्तमं, धन्यवादः भगिनी। योगः शरीरस्य अङ्गानां दृढीकरणं करोति। अस्मिन्नेव क्रमे वयम् आसनानां प्रदर्शनं पश्यामः। आसनानां प्रदर्शनस्य कृते अहं रुक्मणीं, मदन महोदयं, ऋतुं, शैलां च आह्वयामि। नमो नमः सर्वेभ्यः। नमो नमः। नमस्ते, नमः सर्वेभ्यः। सर्वेषां नमस्ते। अद्य पंचविंशत्यधिक-द्विसहस्रवर्षतमे वर्षे वयम् 11तमवार्षिकाचरणं कुर्मः। इदानीं योगमधिकृत्य अस्मिन् प्रेरणासत्रे भवतीनां च हार्दं स्वागतं करोमि। अद्य वयं मिलित्वा योगासनस्य प्रदर्शनं कुर्मः। सर्वप्रथमं वयं प्रार्थनां कुर्मः। त्रिवारम् ओंकारनादम्, अनन्तरं भस्त्रिका, तदनन्तरं लघु आसनं कुर्मः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। हरिः ओम। श्री गुरुभ्यो नमः। हरि ओम। अनन्तरं ओंकारं त्रिवारं कुर्मः। हरि ओम। इदानीं नाडीशोधनं कुर्मः।
हरि ओम् इदानीं भस्त्रिकाक्रियां कुर्मः। हरि ओम् इदानीम् उपविश्य ताडासनं कुर्मः। पञ्चवारम्। एकम् द्वे त्रये चत्वारि पञ्च हरि ओम् इदानीं भुज शोल्डर् रोटेशन् कुर्मः 5 वारम्। नमो नमः गुरुजी। हरि ओम् इदानीं ब्रह्ममुद्रा कुर्मः 5 वारम्। प्रथमः वामतः प्रारम्भं कुर्मः। हरि ओम् इदानीम् अस्तोमा इत्यस्य समापयामः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय ज्योतिर्मा गमय शान्ति शान्ति। धन्यवादः। वस्तुतवन्तः सर्वेषां धन्यवादः। बहु धन्यवादः। धन्यवादः सर्वेभ्यः। अग्रे अहं आराध्या भगिनीम् आह्वयामि। आराध्या भगिनी योगस्य विषये वक्तुम् इच्छति। आराध्या भगिनी। नमो नमः। मम नाम आराध्या सिंह। अहं कक्षायां पठामि। अहं प्रतिदिनं योगं करोमि। योगः विश्वस्य आधारः अस्ति। योगेन विना वयं स्वस्थः सानन्दः च भवितुं न शक्नुमः। सर्वप्रथमं महर्षि पतञ्जलि योगसूक्तं प्रतिपादितम्। सम्प्रति महानगरे प्रदूषणस्य समस्या अस्ति।
एतेन कारणेन जनाः रुग्णः भवन्ति। वयं सर्वे तनावग्रस्ताः भवामः। अतएव अस्माभिः नूनं योगः करणीयः। केवल योगेन वयं स्वस्थः भविष्यामः। गीतायाम् अपि कथ्यते योगः कर्मसु कौशलमः। धन्यवादः। धन्यवाद आराध्या भगिनी, बहु सम्यक् उक्तवती। अधुना एकलगीतं वक्तुं गीता गोने महोदयाम् आह्वयामि। अस्तु मम, सर्वेभ्यः नमो नमः। अहम् एकं गीतं गायामि। ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृतभवनम्। ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृतभवनम्। इष्टिकां विना मृत्तिकां विना केवल सम्भाषण विधया संस्कृत सम्भाषण कलया रचयेम संस्कृत भवनम्। शिशुबालानां स्मितबुधवचने युवयुवतीनां मञ्जुभाषणे रचयेम संस्कृत भवनम्। वृद्धगुरूणां वत्सलहृदये रचयेम संस्कृत भवनम्। ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृत भवनम्। अरुणोदयतः सुप्रभातं शुभरात्रिं निशिसंवदेम। दिवानिशिं संस्कृतवचनेन संस्कृतवचनेन रचयेम संस्कृत भवनम्। रचयेम संस्कृत भवनम्। सोदर सोदरी भावबन्धुरं मातृप्रेमतो बहुजनरुचिरं वचनललितं श्रवणमधुरं रचयेम संस्कृत भवनम्। रचयेम संस्कृत भवनम्। ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृत भवनम्। मूलशिला सम्भाषणमस्य हिन्दुजनैक्यं शिखरमुन्नतं सोपानं श्रवणादिविधानं रचयेम संस्कृत भवनम्। ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृत भवनम्। रचयेम संस्कृत भवनम्। रचयेम संस्कृत भवनम्। धन्यवाद महोदय। सुमधुर गीतं भगिनी, धन्यवादः। अधुना सः समयः आगतः यस्य कृते वयं सर्वे अपि प्रतीक्षारताः आसन्। अतः अहम् अधुना अस्माकं मुख्यवक्तारं श्रीमन्तं डॉक्टर रवीनाथ शुक्ल महोदयं निवेदयामि यत् स्वीयेन ओजपूर्णवचनैः अस्माकं मार्गप्रशस्तं कुर्वन्तु। कृपया श्रीमन्तः डॉक्टर रवीनाथ शुक्ल महोदयाः। महोदय म्यूट् अस्ति महोदय। करोतु। नमो नमः। लक्ष्मी नेत्रोत्पलश्रीः सतत परिचया देश संवर्धमानो नाभी नालीरिंखन मधुकर पटली दत्तहस्तावलम्बः अस्माकं सम्पदोघान विरल तुलसी दाम संजात भूमा कालिंदी कांतिहारी कलयत वपुषः कालिमा कैटभारे शंखचक्रसिधारिणं सहस्रशिरसं श्वेतं प्रणमामि पतञ्जलिं। योगेन चित्त
तस्य पदे न वाचं मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनाम् पतञ्जलिं प्राञ्जलिरानतोऽस्मि पतञ्जलिं प्राञ्जलिरानतोऽस्मि। नमो नमः समेषाम् उपस्थितानां संस्कृतानुरागिणां सज्जनानाम् अस्य मम रवं शृण्वन्ति भवन्तः सर्वे? मम रवं शृण्वन्ति भवन्तः सर्वे? आम महोदय। महोदय। सज्जनानाम् अस्य प्रेरणासत्रस्य मार्गदर्शकाः निदेशकाश्च उत्तरप्रदेशसंस्कृतसंस्थानस्य एवं अस्य कार्यक्रमस्य समन्वयकाः प्रशिक्षकाः भ्रातरः भगिन्यश्च। अद्य अहं भाषाविभाग उत्तरप्रदेशशासनाधीना स्वायत्तशासी संस्था उत्तरप्रदेश संस्कृत संस्थानं लखनऊ द्वारा संचालितं सद्य संस्कृत भाषा शिक्षण कक्षान्तर्गतं योग दिवसम् आधृत्य अस्मिन् प्रेरणा सत्रे भवतां समेषां संस्कृतानुरागिणां स्वागतं व्याहरामः। अद्य योग विषये किञ्चित् वक्तुम् इच्छसि। योगः अतीव महत्वपूर्णः व्यापकः विषयः अस्ति। तर्हि योग विषये स्वकीय विवेक बुद्धिना अहं वक्तुम् इच्छामि। योगस्य संस्कृत भाषायां महत्वपूर्णं स्थानमस्ति। सामान्ये जीवनेपि योगस्य महत्वम् अधिकं वर्तते। योगस्य साहाय्येन वयं बहिः आन्तरिकं च स्वकीयं शरीरं स्वस्थं स्थापयितुं शक्नुमः। योगः न केवलम् अस्माकं शरीरं स्वस्थं स्थापयितुं सहायकः सिद्धः भवति, अपि तु अस्माकं मनः अपि स्वस्थं करोति। योगेन मनसः संवर्धनं शरीरं रोगमुक्तं च भवति। सर्वप्रथमः महर्षि पतञ्जलिः योगसूत्रं प्रतिपादितं योगग्रन्थं पातञ्जल योगदर्शनं सर्वप्रथमं योगस्य ग्रन्थः अस्ति। अस्मिन् पातञ्जल योगदर्शने ग्रन्थे अष्टांग योगस्य वर्णनम् अस्ति। किम् अष्टांग योगम्? तर्हि यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधिश्च नाम अष्टांग योग। योगम् अपि पृथक् पृथक् पद्धतिना वर्गीकरणं कर्तुं शक्नुमः वयम्। यथा हठयोग, राजयोग, कर्मयोग, भक्तियोग, ज्ञानयोगस्य। योग संदर्भे आसनस्य महत्वपूर्णं स्थानमस्ति। आसनेन स्वस्थ मन शरीरस्य निर्माणं भवति। आसनस्य कति प्रकाराः? तर्हि आसनस्य 10 प्रकाराः भवन्ति। किं नाम? पद्मासन, वज्रासन, वीरासन, भद्रासन, सिंहासन, गोमुखासन, धनुरासन, शलभासन, भुजंगासन, शवासनाञ्च। तर्हि व्याकरण दृष्ट्या योग शब्दस्य निष्पत्तिर्जायते युज धातुना घञ प्रत्यये कृते सति योग शब्दस्य निष्पत्तिर्भवति। अस्य योग शब्दस्य अर्थः भवति जुड़ना, एकजुट होना, मिलना। मिलना विद्यया यस्मात् मानव
जीवनस्य सर्वाङ्गीण विकासः भवति, तथा च ब्रह्मविद्यायाः अथवा समाधेः प्राप्त्यर्थम् अग्रेसित भवितुं शक्यन्ते योगसाधकाः, तस्य नाम योग। योगस्य इतिहासः अतीव प्राचीनः। 5,000 वर्षाणि प्राचीना पद्धतिः योगस्य अस्ति। प्राचीने काले भारतवर्षे योगं विभिन्नानि नाम्ना जानाति स्म वयं, यथा योग, ध्यान, साधना च। योगस्य विकासः सिन्धुघाटी सभ्यतायाम् अभवत्। कालान्तरे वैदिककालेपि योगः प्रचलति स्म। योगस्य जनकः महर्षिः पतञ्जलिं मन्यन्ते इतिहासकाराः। येन महर्षि पतञ्जलिना योगदर्शनं व्यवस्थितरूपं प्रददति स्म। योगस्य मूलोद्देश्यः किम्? योगस्य मूलोद्देश्यः एकमात्रम्, आत्मना परमात्मना च मेलनेन समाधेः अवस्थां प्राप्तुं शक्नुमः वयम्। अस्यार्थं योगस्यार्थं ज्ञात्वा अनेकाः साधकाः योग साधनया मोक्ष प्राप्तुं शक्यन्ते। साधकाः योगान्तर्गत यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधिश्च चरणबद्ध पद्धतिना शनैः शनैः कैवल्यम् अपि प्राप्तुं कर्तुं शक्यन्ते। महर्षि पतंजलि पातंजल योग दर्शने उदाहरण रूपे एवं मंगलाचरणेपि अस्य उदाहरणं दत्तमस्ति। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतंजलिं प्राञ्जलिरानतोऽस्मि। अस्य पातंजल योग दर्शनस्य अनेन मंगलाचरण मंत्रेण मन वाणी शरीरं च विशुद्धं कर्तुं शक्यन्ते वयम्। संस्कृत साहित्येषु एवं च अन्यान् संस्कृत ग्रंथेषु योग विषये चिन्तकाः रचनाकारश्च विभिन्नेषु पंक्तिषु योगस्य महत्त्वं प्रतिपादितमस्ति। सर्वप्रथमः महर्षि पतंजलिना स्वकीये पातंजल योग दर्शने उक्तवान्, योगः चित्तवृत्ति निरोधः। किं नाम योगः? चित्तवृत्ति निरोधः नाम योग। अर्थात् मनसः चञ्चलतायाः उपरि नियन्त्रणं कृत्वा आत्मसाक्षात्कारकरणमेव योगः इति पातंजल योग दर्शने महर्षि पतंजलिना स्वीकारोक्तः। गीताचार्यः भगवान् वासुदेवः गीतायां 2 अध्याये 50 श्लोके उक्तवान्, योगः कर्मसु कौशलम्। किं नाम योगम्? योगः कर्मसु कौशलम्। स्वकीये कार्ये कुशलता एव योगः। अपने कार्य में कुशल हो जाना ही योग है। पुनः 2 अध्याये 38 श्लोकेपि भगवान् कृष्णः कथयति, सुख दुःखे समे कृत्वा लाभालाभौ जयाजयौ। सुख दुःख लाभ हानि जय पराजयं समदृष्ट्या पश्यन्नेव योगः। सुख दुख हानि लाभ जय पराजय को जो एक समान दृष्टि से देखे वही योग है। एवमेव 6 अध्याये 35 श्लोके गीताचार्येण भगवान् वासुदेवेन कथितमस्ति, अभ्यासेन तु कौन्तेयः वैराग्येण च गृह्यते। योगं केवलं नैरन्तर्येण वैराग्येण च माध्यमेन प्राप्तुं शक्यते। अभ्यास निरंतरता ही योग को प्राप्त करने का साधन। भगवत्पाद भगवान शंकराचार्येण उक्तमस्ति, शरीरम आद्यं खलु धर्म साधनम्। धर्मस्य साधनं किं? धर्मस्य प्रधानं साधनं शरीरम् अस्ति। शरीरं प्रथमं साधनम् अस्ति। शरीरं स्वस्थं दृढीकरणमेव योगः। किं नाम योगः?
शंकराचार्य मतेन तो शरीरं स्वस्थं कर्तुं शरीरं दृढीकरणमेव योगः। यतोहि धर्मस्य आद्यं वा प्रथमं साधनं शरीरमेव। इत्थं प्रकारेण विशिष्टाद्वैत सिद्धान्ते रामानुज भाष्ये भगवत्पाद श्री रामानुजाचार्येण उक्तः तैलवद्धारा अनवच्छिन्न स्मृति संतान रूपा भक्ति। तैलवद्धारा अनवच्छिन्न स्मृति संतान रूपा भक्ति यथा भक्तौ भक्ति में अपने आराध्य के भक्तौ स्वाराध्य श्री चरण कमलेषु मनसः नैरन्तर्यं तैलधारावद् यदि भवति सैव योगः। हिन्द्यां वदामि, अपने आराध्य के श्री चरणों में व्यक्ति की या साधक की बुद्धि इस प्रकार लगी रहे जैसे तेल की धारा को यदि गिराया जाए और उसमें किसी भी प्रकार का विचलन कर दिया जाए, पंखे से हवा कर दिया जाए, फिर भी धारा हिल सकती है लेकिन धारा टूट नहीं सकती। उसी प्रकार से अपने आराध्य के चरण कमलों में अपनी बुद्धि को, अपनी मति को इस प्रकार से एक निष्ठ बना के रखना कि किसी भी प्रकार का व्यवधान आ जाने पर उसमें विचलन न हो, अस्य नाम योगा। भगवत्पाद रामानुजाचार्य मतेन अस्य अयं भक्ति योगी अस्ति। भगवत्पाद रामानुजाचार्य से मतः भक्ति योगा। एवं प्रकारेण हठ योग प्रदीपिकायां हठ योग प्रदीपिकाकारेण उक्तं प्राणायामेन युक्तेन सर्वराग क्षयो भवेत्। प्राणायाम करने से सभी प्रकार के रोग दोष समाप्त हो जाते हैं। हठ योग प्रदीपिकायां पुनः उक्तं हठ योग प्रदीपिकाकारः आसने स्थितः सुखम योगः। पतंजलि योग सूत्रे महर्षि पतंजलिना उक्तं ध्यानं निर्विषयं मनः। ध्यानं निर्विषयं मनः। पतंजलि योग सूत्रे पुनः पतंजलिना उक्तं तत्र स्थितो यत्नो ध्यासः। भगवान् बादरायण वेदव्यासः उक्तवान् योगेन देहम् अधिगच्छति। पुनः गीतायां भगवतः श्री कृष्णचंद्रेण उक्तं योगस्थः कुरु कर्माणि संगम त्यक्त्वा धनंजय तपस्विभ्योऽधिको योगी। ये 6वें अध्याय में पुनः भगवान ने ऐसा कहा। एवं प्रकारेण योग वासिष्ठे ग्रंथे अपि योगस्य ग्रंथः सर्वं योगेन साध्यते। किमपि कार्यं केन प्रकारेण साध्यते तर्हि योग वासिष्ठ कार्येण स्वीकारः कृतः कि सर्वं योगेन साध्यते। योग से सब कुछ संभव। गीतायां भगवान श्री कृष्णेन उक्तं समत्वं योग उच्यते। समदृष्टि में ही समदृष्टि रखना ही योग है। मनः प्रशमः योगः। भगवान बादरायण ही वेदव्यासः महाभारते उक्तं महाभारत वचनं मनः प्रशमं योगः। व्यासेन श्रीमद् भागवत महापुराणे उक्तं कायेन वाचा मनसेन्द्रियैर्वा। गीतायां भगवतः श्रीकृष्णचन्द्रेण उक्तं न योगो यस्मिन् दुष्करः। पतंजलि योग सूत्रे महर्षि पतंजलि ना उक्तं योगः आत्मसंयम। योगस्य नाम किम? तो आत्मसंयम नाम योगः। आत्मानुशासन, अपने आप में अनुशासित रहना ही योग है। इत्थं प्रकारेण वेदांत सूत्रे अपि वेदांत सूत्रकारः स्वीकारः कृतः वेदांत सूत्रकारेण सत्यं योगस्य मूर्तिः। सत्यं योगस्य मूर्तिः। इत्थं प्रकारेण संस्कृत साहित्ये विभिन्न रचनाकाराः, विभिन्न विद्वांसाः, विभिन्न
व्याख्याकारास्य सर्वे एकस्वरेण स्वीकृतवन्तः योगः परमावश्यकः। भारतीय जीवन दर्शनस्य मुख्य विषयः योग दर्शनम् अस्ति। निष्कर्षतः वयं वक्तुं शक्यते यत् संस्कृत साहित्ये योगसारः ज्ञानञ्च समाहितः वर्तते। अयं तु न केवलं शारीरिक अभ्यासः अपितु मानव जीवनस्य दर्शनम् अस्ति। योगेन मनः शान्तः भवति, शरीरः दृढः भवति, आत्मनां च शुद्धिर्भवति। आधुनिके अव्यवस्थित रूपेण गतिशीलेषु मानव जीवनेषु योगस्य महती आवश्यकता वर्तते। यतोहि अव्यवस्थित जीवनचर्यायाः विरामः कर्तुं शक्यते योगः। अतः योगाभ्यासः अवश्यमेव करणीयः। एवं प्रकारेण वयं कथयामि, समाजस्य प्रत्येक जनाः दृढ़ निश्चयं करणीयम् कि अहं प्रतिदिनं 5 निमेषं योगं करोमि। आत्मरक्षार्थं, शरीररक्षार्थं 5 निमेषं 10 निमेषं योगम् अवश्यमेव करणीयम्। आगामी 21 दिनाङ्के जून मासे वयं संकल्पं कुर्मः, मन मस्तिष्क शरीरेण सह स्वकीय संस्कृतेश्च रक्षार्थम् अद्यारभ्य जीवनपर्यन्तं वयं सर्वे जनाः योगाभ्यासं करिष्यामः। बंधुओं, स्वस्थ शरीर में, स्वस्थ मस्तिष्क में ही स्वस्थ शरीर का वास होता है। हमें अपने शरीर को, अपने मन को, अपनी आत्मा को अनुशासित रखने के लिए, स्वस्थ रखने के लिए योगाभ्यास आवश्यक है। इस योग विषयक इस कार्यक्रम में मैं अपने बुद्धि विवेक के अनुसार अपनी इस वाणी को यहीं पर विराम देता हूं और आप सभी का धन्यवाद करता हूं। आपने मुझे यहाँ पर बोलने का अवसर दिया। जयतु संस्कृतम, जयतु भारतम, जयतु जयतु संस्कृत मातरम। धन्यवाद। आदरादान व्याहरामि। भवतः आशीर्वचनेन ओजवचनेन वयं सर्वे अपि प्रेरिताः। पौनः पुण्येन धन्यवादाः महोदयाः। धन्या भारत भूदेशा, धन्या अस्माकं परंपरा। सम्प्रति समागतेभ्यः धन्यताम् आविष्कर्तुं मीना भगिनीं निवेदयामि। मीना भगिनी। सर्वेभ्यो नमस्काराः, धन्यवादाः भगिन्यै। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन प्रेरणा सत्रं समाचर्यते। तस्य अंतर्गते आयोजिते कार्यक्रमे अस्मिन् सर्वप्रथमम् अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। पुनश्च अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परम विद्वांसाः अस्मिन् मध्ये समागताः सन्ति। तावदहं समागतेभ्यः देवरिया मध्ये संत कबीर नगरे स्थिते श्री सांग वेद आदर्श संस्कृत महाविद्यालये व्याकरण विभागे अध्यक्ष पदम् अलङ्कुर्वाणाः सन्ति। तथा च अस्य कार्यक्रमस्य मुख्य वक्तृभ्यः डॉक्टर रविनाथ शुक्ल महोदयेभ्यः अहं हार्दं धन्यवादं करोमि। महोदयाः अस्मिन् कार्यक्रमे आगत्य योगस्य विषये अस्माकं कृते सविस्तरेण उक्तवन्तः। महोदयाः न तु उक्तवन्तः, अपि तु योगं कथं
वयं स्वजीवने आनयामः तस्य विषयेपि महोदयाः अस्मान् प्रबोधितवन्तः। महोदयाः भगवद्गीतायाः 18 अध्यायेषु योगविषये सविस्तरेण अस्मान् प्रबोधितवन्तः, तथा च अनेन प्रबोधनेन अवश्यमेव अस्माकं ये केऽपि प्रतिभागिनः सन्ति ते सर्वे अवश्यमेव लाभान्वितः अभवन्। पुनश्च महोदयाः भक्तियोगः योगदर्शन विषये बहु सम्यक्तया यथा अस्मान् बोधितवन्तः तद् सर्वं श्रुत्वा एवं चिन्तयामः, यदि वयं योगं प्रतिदिनं कुर्मः चेत् कदापि वयं रुग्णः एव न भवामः। अतः महोदयस्य अन्तिम कथनमपि आसीत् यत् अस्माभिः प्रतिदिनं योगाभ्यासः करणीयः। यदि वयं दिवसः अस्ति, तस्मात् दिवसात् आरभ्य वयं प्रतिदिनं योग कुर्मः चेत् सर्वदा स्वस्थः प्रसन्नः च भवामः। अतः एतादृश वक्तव्येन वयं सर्वे बहु लाभान्वितः अभवन्। अतः महोदयानां पुनः पुनः धन्यवादं करोमि। महोदयानां बहु बहु धन्यवादाः। उत्तर प्रदेश संस्कृत संस्थान पक्षतः अपि अहं बहु बहु धन्यवादं करोमि। पुनश्च अस्मिन्नेव क्रमे सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः माननिदेशकेभ्यः विनय श्रीवास्तव महोदयेभ्यः अपि अहं हार्दं संस्थानेन संचालितायाः समग्र संभाषण योजनायाः यः पर्यवेक्षकं करोति तस्मै योजना प्रधानेभ्यः भगवान सिंह चौहान वर्येभ्यः अपि अहं हार्दं धन्यवादं विज्ञापयामि। समग्र प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुधीष्ट कुमार मिश्र महाभागेभ्यः अपि अहं हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने कक्षा प्रबंधने प्रशिक्षक प्रबंधने च निरन्तरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः श्री धीरज मैठाणी, श्री दिव्यरंजनः, सुश्री राधा शर्मा इति एतेभ्यः अपि अहं हार्दं धन्यवादं विज्ञापयामि। सत्र संचालने सहकृद्वदेभ्यः अमित सांवेदी, दीपमाला, डॉक्टर प्रेरिका, विष्णुकुमारश्च इति एतेभ्यः अपि अहं सादरं धन्यवादं विज्ञापयामि। कार्यक्रमे ये प्रतिभागिनः मंगलाचरणं प्रतिभा प्रदर्शनम् इति एतेषु ये केऽपि भागग्रहणं कृतवन्तः तेषु अपि अहं पुनः पुनः धन्यवादं करोमि। तेभ्यः शिक्षार्थिभ्यः अन्येभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। पुनः पुण्येन पुनरेकवारं सर्वेभ्यः धन्यवादाः। जयतु संस्कृतं, वदतु भारतं। नमो नमः। धन्यवादः महोदय। भवत्याः अपि अनेकशः धन्यवादाः भगिनी। सम्प्रति सत्रमिदं सम्पूर्तियाति। भवन्तः अत्र समागत्य सहभागं कृतवन्तः, अतः भवतां समेषां कृते धन्यवादः। अधुना सत्रस्य अन्तिमे शान्तिमन्त्रस्य वक्तुं नीतू सक्सेना महोदयाम् आह्वयामि। सर्वे नमो नमः। नगरे नगरे ग्रामे सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्य सौंदर्य समीरा ज्ञान जला चल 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 प्रभु दिस दिस पावन संस्कृत धारा, पावन संस्कृत धारा। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु
निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः। धन्यवादः। अधुना सूचनादानाय श्रीमान् विष्णुकुमार पाठक महोदयं निवेदयामि। नमो नमः सर्वेभ्यः। सूचना एषा एव अस्ति, वयम् आगतवन्तः एषः मात्र अद्यतनी अधुना पर्यन्तं छत्रस्य कृते एव आसीत्। श्वः आरभ्य वयं यस्य कक्षायां पठति एव सन्ति इति। धन्यवादः। धन्यवाद महोदय। अस्तु, मीना भगिनी। इदानीं सत्रं समाप्यते। सर्वे गन्तुम् अर्हन्ति। नमो नमः। धन्यवादाः सर्वेभ्यः। नमो नमः। धन्यवादः महोदय। नमो नमः। नमो नमः। नमो नमः। परश्वः वयं पुनर्मिलामः। श्वः अवकाशः वर्तते। नमो नमः। प्रशिक्षकः अत्रैव भविष्यन्ति, अन्ये सर्वे गन्तुम् अर्हन्ति। नमो नमः। धन्यवादः। नमो नमः पुनर्मिलामः। नमो नमः। पुनर्मिलामः। धन्यवादः। धन्यवादः।